ॐ सकलजननीस्तवः पञ्चमः। ॐ नमस्त्रिपुरसुन्दर्यै। ॐ आजानन्तो यान्तिशयमश्यं मन्योनिकल्हैरमि मायाग्रन्थौ तव परिलुठन्तः समयिनः। जगन्मातार्जन्मजर भयतमः कौमुदी वयं नमस्ते कुर्वाणः शरणमुपयामो भगवतीम्। वचातर्कगम्यस्वरसपरमानन्दविभव प्रबोधाकाराय द्युतितुलितनीलोत्पलरुचे शिवस्याराध्याय स्तनभरविनम्राय सततं नमो यस्मै कस्मैचन भवतु मुग्धाय महसे। लुठद्गुञ्जाहारस्तरभर नम्नमध्यलतिकामुदञ्च धर्माम्बः कणगुणितनीलोत्पलरुचं शिवं पार्थत्राणप्रवण मृगयाकारगुणितं शिवामन्वज्ञान्तीं शौरमहं मन्वे शौरीम्। मिथः केशाकेशप्रधननिधनास्तदर्गघटना बहुश्रद्धा भक्तिप्रणयविषयाश्चाप्तविदयः प्रसीद प्रत्यक्षी भव गिरिस्ते देहि शरणं निरालम्बं चेता परिलुठति पारपल्वमिदं शूनां वा वह्निर्वा खगपरिषदो वा यदशनं कदा केन क्वेति कच्चिदपि न कश्चित् कलयति अमुष्मिन् विश्वासं विजहिः ममाहनाय वपुषि प्रपद्येथा चेतः सकलजननीमेव शरणम्। अनाद्यान्ताभेदप्रणयरसिकापि प्रणयिनी शिवाशीर्यत्वं परिणयविधौ देवि गृहिणी सवित्री भूतानामपि यदुद्भूशैलतनया तद्येतत्संसारप्रणयमहानाटकसुखं ब्रुवन्ते के तत्त्वं भगवति सदन्ये विदुरसत्परे मातः प्राहुस्तव सदसदन्येषु कवयः परिणयतत्सर्वं समभिदधते देवि सुधया तद्येतत्मायाविलसतम् अशेषं ननु शिवे तडितकोटिज्योतिदुदलित षड्ग्रन्थिगहनं प्रविष्टं स्वाधारं पुनरपि सुधावृष्टिवपुषा किमप्यत्रिंशत्किरणसकलीभूतं निशं भजेदाम श्यामं कुचभरनतं बर्बरकचं चतुष्पत्तन्तः षड्दलभगपुटन्तः त्रिवलयस्फुरद्युद्युतवह्निद्युमन्यत्तावद्युतिते षडश्रम्भित्वादौ दशदलमथ द्वादशदलं कलाश्रं च द्वयश्रं गतवति नमस्ते गिरिस्ते। कुलं केचित् प्राहुरकुलं अन्ये तौ बुद्धाः परे तत्संवेदं समविदधते कौलम् अपरे चतुर्णामप्येषमुपरि किमपि प्राहुरपरे महामाये तत्त्वं तव कथममि निश्चन्नुमहे। षड्ध्वान्यानीं प्रलयविकोटिप्रतिरुचा रुचा भस्मीकृत्य स्वपदकमलप्रभवशिरसां वितन्वानः शैवं किमपि वपु इन्दीवररुचिः कुचाभ्यानम्रः शिवपुरस्कारो विजयते। प्रकाशानन्दाभ्यां विदितचरीं मध्यपदवीं प्रविश्य त्वयद्वन्द्वं रविशशिसमाख्यं कवलयन् प्रविश्योधर्वं नादं लयदहन भस्मीकृतकुलः प्रसादात्ते जन्तुः शिवं कुलमम्ब प्रविशति। प्रियङ्गूश्यामाङ्गी अनुडतवरसः किसलयां समुन्मीलनमुक्ताफल बहुलनेपथ्यकुसमां स्तनद्वन्द्वस्फारस्तव कन्मितां कल्पलतिकां सकृध्यायन्ता त्वां ददति शिवचिन्तामणिपदम्। षडाधारावर्त्य अपरिमितमन्त्रोर्मिपटलैश्चलनमुद्राफेनैः बहुदलदैवतजशैः क्रमस्रोतोभित्वं वहसि पर्णादामृतनदीं भवानि प्रत्यग्रा शिवचिदमृदाब्धिप्रणयिनी महीपाथो वह्निश्वसनविदयात्मेन्दु रविभिवपुग्रस्तैरंशैरपि तव कियानम्ब महिमा आमून्यालोक्यन्ते भगवति न कुप्यणुतरामवस्थां प्राप्तानि त्वयि तु परमव्योमवपुषे। मनुष्यातिर्यञ्चो मरुत् इति त्रैलोक्यमिदं भवाम्बोधौ मग्नं त्रिगुणलहरीकोटिलुटितं कटाक्षि चेतदत्र क्वचन तव मातः
करुणया शरीरी सद्योऽयं व्रजति परनानन्दतनुतां कलां प्रज्ञामाद्यां समयानुभूतिं समरसां गुरुं पारम्पर्यं विनयमुपदेशं शिवकथां प्रमाणं निवारणं परमतिभूतिं परगुहां विद्धिं विद्यामाहु सकलजननीमेव मुनयः प्रलीने शब्दौघे तदनुविरते बिन्दुविभवे ततस्तत्त्वे चटाध्वनिभिरुनुपाधिन्युपरते श्रिते शाक्ते परन्युकलितचिन्मात्रगहनां स्वसंविति योगी रसयति विशाख्यां परतनुं परानन्दकारां निर्विधिष्वैश्वर्यवपुषं निराकारज्ञानप्रकृतिमच्छन्नकरुणां सवित्रीं भूतानां निरतिशयद्धामासपदपदां भवो वा मोक्षो वा भवतु भवतीमेव भजतां जगत्काये कृत्वा तमपि हृदयेतच्च पुरुषे पुमांसं बिन्दुस्थं तमपि परनादाख्यगहने तदेतज्ज्ञानाख्ये तदपि परमानन्दविभवे महाव्योमाकारे तदनुशीलो विजयते विधे विद्ये वेद्ये विविधसमये वेदजननि विचित्रे विश्वाद्ये विनयसुलभे वेदगुलके शिवाज्ञे शीलस्थे शिवपदवदान्ये शिवनिधे शिवे मातार्मह्यं त्वयि वित्तरभक्तिं निरूपमां विधेर्मुण्डं हृत्वा यत्कुरुत् पात्रं करतले हरिं शूलप्रोतं यद् अगमांस आभरणताम् अलञ्चक्रे कण्ठं यदपि गरलेनाम्बगिरिशः शिवस्थायाः शक्ते ददिदम् अखिलं ते विलसितं विरञ्चाख्या माताः सृजसि हरिसंज्ञां त्वमवसि त्रिलोकीं रुदाख्या हरिसि विदधासीश्वरदशां भवन्ति सदाख्या शिवयसि च पाशौगदलिनी त्वमेवनेका भवसि कृतवेदैर्गिरिसुते मुनीनां चेतोभिः प्रमिदितकषायै अपि मनाग् अशक्ये संस्पृष्टुं चकितचकितैरम्ब सततं श्रुतीनामूर्धनः प्रकृतिकठिनः कोमलतरे कथं ते विन्दन्ते पदकिसलये पार्वतीपदं तडिद्वल्लीं नित्यामृतसरितं पाररहितां मलोत्तीर्णां ज्योत्स्नां प्रकृतिगुणग्रन्थिगहनां गिरां दूरां विद्यामन्वितकुचां विश्वजननीमपर्यन्तां लक्ष्मीम् अभिददति सन्तो भगवतीम् शरीरं शित्याम्बः प्रभृतिरचितं केवलम् इदं सुखं दुःखं चायं कलयति पुमांसि चेतन इति सुपुटं जनानोऽपि प्रभवति न देहि रह्यतुं शरीराहङ्कारं तव समय बाह्यो गिरिसुते पिता माता भ्राता सुहृद अनुचरः सद्मगृहिणी वपुः पुत्रो मित्रं धनमपि यदा मां विजहति तदा मे भिन्दाना सपदि भयमोहान्धतमसं महाज्योत्स्ने मातार्भव करुण्ययासि निदधति करी सुता दक्षस्यादौ किल सकलमाता तमुद्भूः सदोषं तं हित्वा तदनु गिरिराजस्य तनया अनाद्यान्ता शम्भोर्पृथगपि शक्तिर्भगवती विवाहाद्यायात्सीत्यहः चरितं वेति तव कः कणः दीप्तानां रविशशिकृशानुप्रभृतयः परं ब्रह्म शुद्रं तव नियतमानन्दकणिका शिवादित्यक्षन्तं त्रिवलयतनुः सर्वं मुदरे तवास्ते भक्तस्य सुपुरसि हृदि चित्रं भगवति त्वया यो जानीते रचयति भवत्यैव सततं त्वच्चैत्यम्ब तमसि निखिला यस्य तनवः गताः साम्यं शम्भुर्वहति परमं व्योम भवति तथाप्येवं हित्वा विहरति शिवस्येति किमिदं पुरः पश्चादन्तर्बहिर्परिमेयं परिमितं परं स्थूलं सूक्ष्मं सकुलं अकुलं गुह्यं अगुहं दवीयो नेदीयः सदसदिति विश्वं भगवतीं सदा पश्यन्त्याज्ञां वहसि भुवनशोभजननीं मयूखः पूष्णीव ज्वलन् इव तद्दीप्तिकणिकः पयोधौ कल्लोलप्रतिहत्महंनीव पृशतः उद्येत्युद्येत्यम्ब त्वयि सह निजतात्विककुलैर्भजन्ते तत्त्वौगाः
प्रशमं मनुकल्पं परवशः विधुर्विष्णु ब्रह्मा प्रकृतिरनुरात्मा दिनकरः स्वभावो जैनेन्द्रः सुगतिमुनिराकाशमनिलः शिवः शक्तिश्चेति श्रुतिविषयतां तामुपगतां विकल्पैरेभिस्त्वाम् अभिदधति सन्तो भगवतीं प्रविश्य स्वं मार्गं सहजदयया देशिकदृशा षडध्वान्तौगुचदुरागणनातीतकरुणां परानन्दकारां सपदि शिवयन्तीमपि तनुं स्वात्मानं धन्याश्चिरमुपलभन्ते भगवतीं शिवः त्वं शक्ति त्वमसि समया त्वं समयिनी त्वमात्मा त्वं दीक्षा त्वम् अयम् अणिमारादिगुणगणः अविद्या त्वं विद्या त्वमसि निखिलं तं किम् अपरं पृथक् तत्त्वं तत्त्वो भगवति न वीक्षामि असंख्ये प्राचीनैर्जननि जननैर्कर्मविलयाद्गते जन्मन्यन्त गुरुवपुषमसाद्य गिरीश्म अवाप्याज्ञां श्रैवीं क्रमतनुरपि त्वां विदित्वानेयं त्वत्पूजास्तुतिविरचनैनवदिवसान् यत्शतपत्रं कमलं मुदितं तस्य या कर्णिकाख्या योनितस्या प्रततम् उदरे यत्तोङ्कारपीठं तस्मिन्नन्तः कुजभरनतां कुण्डलितः प्रवृतां श्यामाकारां सकलजननीं सन्ततं भावयामि भुवि क्वैस्य कृशानो मरुतेखे शशाङ्के सवितरि यजमाने अप्यष्टधा शक्तिरेका वहति कुचभराभ्यां या विनम्रापि विश्वं सकलजननी सा त्वं पाहि मामित्यवश्यम् इति श्रीधर्माचार्यविरचितायां पञ्चस्तव्यां पञ्चमः सकलजननीस्तवः। ॐ नमस्त्रिपुरसुन्दराय।